इच्छामि। अस्मत्परितः विद्यमानानां चराचराणां सुस्थितिरेव परिस्थितिरिति पदेन अवगच्छामः। मानवजीवने परिस्थितिः अमूल्यप्रभावं कलयति। पुरातनकाले यदा मानवाः अरण्येषु भवनरहितः वसन्तः असन्, तदा ते परिस्थितेः आश्रयणः सन्तः अवसन्। पुरातनमानवाः प्रकृतिविभवानां सहायं स्वीकृतवन्तः। एवं च एकत्र वासं कृत्वा परितस्य शुचित्वविषयेऽपि ते आकुलाः सन्तः। परिस्थितिसंरक्षणविषयेऽपि ते श्रद्धालु आसन्। अद्यतनकाले मानवाः नूतनजीवितशैली अवलम्बन्ति। तस्मात् वासव्यवस्था परिष्कृता। भूमौ भवनानि जनसङ्ख्यानुपातेन वर्धितानि। कर्ममण्डले अपि परिवर्तनम् अभवत्। मानवस्य कृते बहुशः कार्यशालाय भूमौ रोपिताः। यन्त्रसहायेन मानवाः भिन्नभिन्नकार्याणि साधयितुं समर्थाः अभवन्। तद्वारा भूमौ परिवर्तनानि आगतवन्तः। नूतनकार्यशालानां निर्माणाय पर्वतानां समतलीकरणं तथा कृषिभूमौ मृत्पूरणं च अकुर्वन्। नद्या सैकतगर्तैः विकलाः अभवन्। स्वाभाविकरीत्या यः क्रमः प्रकृत्या स्वीकृतः आसीत् तस्य भङ्गः मानवेन अकारि। उन्नतप्रदेशात् वृत्तिकाम् आदाय समतलं कर्तुं मानवेन अयतन्तः। नवीनानि सौधानि निर्मितवन्तः। तद्वारा जलकणानां सुगमगतिः अविरुद्धम् अकारि। एवं मानवाः स्वार्थलाभाय परिवर्तनानि कृतानि। परिस्थितेः सुस्थितिः असन्तुलिता जाता। अनेन वैषम्येन मानवानां स्वस्थता च उपागता। शारीरिकावस्थायाः असन्तुलिता जाता। रोगावस्था जायते। शरीरस्य शीतोष्णसहिष्णुता न्यूना जाता। तस्य फलतया विभिन्नाः रोगाः अपि समायन्ति। रोगावसरे औषधपानेन शरीरसौख्यं लभते इति कृत्वा औषधपानं क्रियते। तद्वारा नूतनरोगाः उद्भवन्ति। एवं रोगादिरोगं प्राप्य चिकित्सालयेषु बद्धः भवन्ति। रोगाः वायुमार्गेण जलमार्गेण च आगच्छन्ति। परिस्थितेः मलिनीकरणात् एवं भवति। परिस्थितेः क्रमभङ्ग एव आधुनिकलोकस्य शिथिलतायाः प्रधानकारणं। तस्य उदाहरणं भवति इदानीन्तनकाले प्रवर्तमानः प्रलयः, वृक्षाणां कर्तनं, पर्वतानां समतलीकरणं, नदीनां प्रवाहभङ्गीकरणं च कारणानि भवन्ति। प्रलयात् अनेकेषां भवनानि नष्टानि। भूमिः मृत्पातेन नाशितः। जलोत्प्लवेन सर्वत्र नाशितः प्रवर्तः। प्रलयानन्तररोगव्यापनं सम्भवति। ज्वर, H1N1, न्यूमोनिया, स्माल् पाक्स् इत्यादि रोगाः अस्य अनुबन्धतया आगम्यमानाः भवन्ति। आरोग्यकेरलस्य सुस्थितिः परिस्थितिसंरक्षणेन एवं भवति। केरलस्य सुरक्षार्थम् अस्माकम् आरोग्याय परिस्थितेः सुरक्षार्थं च वयं सर्वे यतामहे। परिस्थितिसंरक्षणे श्रद्धालु भवेम, जागरूक भवेम इत्युक्त्वा अहं विरमामि। धन्यवादः।